वनितापि तरुणातपं करुणया हरन्ति नृणाम् अभङ्गुरतनुत्विषां वलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। अद्य रसगंगाधरे रसस्वरूप विषयकं षष्ठं मतं विचारणीयं वर्तते। काव्य प्रकाशादौ श्रीशङ्कुकस्य रसस्वरूप विषयकं मतं यद् विचारितं तस्य सारांशः रसगंगाधरे उपस्थाप्यते। श्रीशङ्कुकः शकुन्तला विषयकरत्यादीनां नटरूपे पक्षे अनुमानं स्वीकरोति। सहृदयाः नटरूपे पक्षे शकुन्तला विषयकरत्यादि रूपाणां साध्यानाम् अनुमानं कुर्वन्ति, यत्र अनुमितेः साधनानि विभावानुभावव्यभिचारिणः भवन्ति। शङ्कुकस्य रसस्वरूप विषयकमतस्य विचारः पंडितराजेन अनेन वाक्येन कृतः। दुष्यन्तादि गतः रत्यादिः नटे पक्षे दुष्यन्तत्वेन गृहीते विभावादिभिः कृत्रिमैः अपि अकृत्रिमतया गृहीतैः भिन्ने विषये अनुमिति सामग्र्याः बलवत्वात् अनुमीयमानः रसः इति अपरे श्रीशङ्कुक प्रभृतयः कथयन्ति। किं कथयन्ति? दुष्यन्तादिगतः रत्यादिः रसः उच्यते। दुष्यन्तादीन् गतः दुष्यन्तादौ विद्यमानः शकुन्तलादि विषयकः यः रत्यादिः वर्तते स एव रसः। रत्यादिः रसः उच्यते। कीदृशः स रत्यादिः? तर्हि उच्यते दुष्यन्तादिगतः। दुष्यन्तादीनामेव अनुकार्याणां रत्यादिः रसः उच्यते। तर्हि उच्यते कीदृशः रत्यादिः रसः? तर्हि अपरं विशेषणं दत्तम् अस्ति अनुमीयमानः, अनुमितेः विषयी क्रियमाणः। अनुमिति रूपं यज्ज्ञानं वर्तते तस्य ज्ञानस्य विषयः यः रत्यादिः स रसः उच्यते। तर्हि कुत्र अनुमीयमानः, केन च अनुमीयमानः इति प्रश्नः भवति। तर्हि कुत्र अनुमीयमानः? पक्षः कः वर्तते तत्र? अनुमान प्रकरणे एते त्रयः शब्दाः प्रयुज्यन्ते, पक्षः, सपक्षः, विपक्षः। यत्र साध्यस्य संदेहः भवति स पक्षः उच्यते। यत्र तु साध्यः निश्चितः भवति स सपक्षः उच्यते। किन्तु यत्र साध्यस्य अभाव एव निश्चितः भवति स विपक्षः उच्यते। पर्वते वह्निः कदाचित् भवति कदाचित् न भवति, अतः पर्वते वह्नि विषयकः संदेहः भवति। वह्निः तत्र साध्यः उच्यते। तर्हि वह्नि रूपः साध्यः यत्र संदेहस्य विषयः भवति स पक्षः उच्यते। पर्वतः अस्ति पक्षः, किन्तु महानसे वह्निः निश्चितः भवति। महानसे धूमदर्शनेन वह्नेः तत्र निश्चयः जायते, संशयः तत्र न भवति। अतः निश्चितः साध्यः वर्तते, अतः महानसं सपक्षः उच्यते। किन्तु तडागः यः वर्तते तत्र तडागे वह्निः न भवति, तत्र वह्नेः
अभावः एव निश्चितः भवति। अतः तडागः उच्यते विपक्षः। तर्हि संदिग्ध साध्यः पक्षः, निश्चित साध्यः सपक्षः, निश्चित साध्याभावः विपक्षः उच्यते। यत्र साध्याभावः एव निश्चितः भवति। यत् पक्षे भवति सपक्षे भवति किंतु विपक्षे न भवति तत् लिंगम अनुमितेः साधनम उच्यते, अनुमानस्य साधनम उच्यते। धूमः यः भवति स पर्वतेऽपि भवति अर्थात पक्षेऽपि भवति, एवं महानसेऽपि भवति सपक्षेऽपि भवति, किंतु विपक्षे यत्र बहनेः अभावः अस्ति तत्र धूमः अपि न भवति। एवं पक्षवृत्तिता सपक्षवृत्तिता विपक्षे अवृत्तिता च यस्मिन् भवति तदेव लिंगम भवति। पक्षे एव साध्यस्य संदेहात् अनुमितिः भवति। यदा चक्षुषा पर्वते धूमः दृश्यते किंतु बहनिः चक्षुषा न दृश्यते तदा धूमदर्शनेन पर्वते बहनेः अनुमितिः भवति। अतः धूमेन अनुमीयमानः भवति बहनिः। तथैव अत्र रत्यादयः ये सन्ति ते बहनिवत् साध्या भवन्ति। सहृदयाः नाटकं पश्यन्ति, रंगमंचे नटं पश्यन्ति। नटः अभिनयेन विभावम् अनुभावादि रूपां चेष्टां चेष्टादि रूपम् अनुभावं व्यभिचारिणं च प्रदर्शयति। तत्र आसीनाः सहृदयाः ये सन्ति ते नटे या चेष्टा वर्तते, चेष्टा रूपः यः अनुभावः वर्तते तस्य ज्ञानं प्रत्यक्षेन कुर्वन्ति। नटेन सह सहृदयानां चक्षुषः सन्निकर्षः संबंधः भवति। चक्षुषा संयुक्तः भवति नटः। एवं तत्र नटे समवाय संबंधेन अभिनय रूपा चेष्टा रूपा क्रिया तिष्ठति। अतः संयुक्त समवाय सन्निकर्षेण नटगतानां चेष्टानां अनुभावानां प्रत्यक्षं सहृदयाः कुर्वन्ति। यथा पर्वते धूमस्य प्रत्यक्षं क्रियते तत्र भवति चक्षुषा धूमः संयुक्तः भवति। अतः संयोग सन्निकर्षेण धूमस्य ज्ञानं भवति। एवं धूमे ज्ञाने जाते तदनन्तरं प्रक्रिया अन्या भवति, तत्यज्यते। यदा ज्ञायते धूमस्य संबंधः बहनिना भवति। अतः बहनी संबद्ध धूमस्य यत् ज्ञानं वर्तते व्याप्तिः नाम नित्यः संबंधः एव अस्ति। तर्हि बहनी व्याप्ति विशिष्टः यः धूमः तस्य ज्ञानं प्रत्यक्षात्मकं भवति। तेन पर्वते चक्षुषा असंयुक्तः यः वर्तते बहनिः तस्य अनुमानं भवति। तथैव अत्र नटे अनुमानं भवति। नटे विभावादीनां ज्ञानं भवति। नटगत चेष्टायाः ज्ञानं संयुक्त समवाय सन्निकर्षेण भवति। एवं नटी अपि तत्र शकुन्तलादि रूपेण स्थिता भवति। अतः विभावः अपि यः तत्र वर्तते सोपि चक्षुषा साक्षात् क्रियते। एवं विभावानुभाव व्यभिचारिणां ज्ञानात् नटे शकुन्तलादि विषयक रत्यादिः अनुमीयते।
अत्र रत्यादिः साध्यः वर्तते। स साध्यः तत्र नटे कदाचित् भवति कदाचित् न भवति, रामादौ अपि कदाचित् भवति अथवा न भवति। एवं नट रूपे पक्षे नटः वर्तते पक्षः, रत्यादीनां तत्र कदाचित् अभावस्य अनुमानं भवति कदाचित् च रत्यादीनाम् अनुमानं भवति। रत्यादयः निश्चयेन लोकव्यवहारे दृश्यन्ते। यत्र लोके नायिकादिः भवति तत्र तस्य दर्शनेन नायके रागिनी पुरुषे रागवती पुरुषे रत्यादीनां स्थितिः निश्चिता भवति। अतः ते रागिनः पुरुषाः सपक्षाः भवन्ति। किन्तु यः वीतरागः वर्तते अथवा नपुंसकः यः वर्तते तत्र रत्यादीनाम् अभावः एव निश्चितः भवति। एवं अत्र साध्यः वर्तते रत्यादिः, तस्य अनुमानं भवति। तद्दुष्यन्तादि गतः यः रत्यादिः स भवति अनुमितेः विषयः। एवं अनुमिति विषयतां प्राप्तः रत्यादिः रसः उच्यते। कुत्र अनुमीयते तर्हि नटे पक्षे, नट रूपे पक्षे रत्यादीनाम् अनुमानं भवति। अनुमानस्य कर्तारः सहृदयाः भवन्ति। अत्र शंका भवितुम् अर्हति यत् नटः यदि पक्षः वर्तते स नटत्वेन यदि ज्ञायते अयं नटः इति, तदा तु तत्र दुष्यन्त गतरत्यादीनाम् अभावः अस्ति। तर्हि कथम् अनुमानं भवति? तदर्थं नटे इत्यस्य विशेषणं दत्तं वर्तते दुष्यन्तत्वेन गृहीते। गृहीते अर्थात ज्ञाते। रंगमंचस्थः यः नटः स दुष्यंत रूपेण ज्ञायते, अयं दुष्यन्तः इति। तो सहृदयानाम् आत्मनि अयं नटः दुष्यन्तः इति यद् ज्ञानं वर्तते, इति यद् ज्ञानम् अस्ति तद् ज्ञानं सम्यक् ज्ञानम् इति वक्तुं न शक्यते। यथार्थ ज्ञानं न वक्तुं शक्यते। यतो हि नटे दुष्यन्तत्वं नास्ति, अतः संशयात्मिका एषा प्रतीतिः नास्ति। एवं संशयात्मिका सम्यक् ज्ञान रूपा यथार्थ रूपा प्रतीतिः एषा नास्ति। प्रतीतिः या भवति, ज्ञानं यद् भवति तत् चतुर्धा विभक्तं वर्तते काव्य प्रकाशे। सम्यक् प्रतीतिः, एवं च संशयात्मक प्रतीतिः, सादृश्य प्रतीतिः, एवं मिथ्या प्रतीतिः, अतः अर्थात भ्रमात्मिका प्रतीतिः। तो अयं नटः इति सहृदयनिष्ठं यद् ज्ञानं वर्तते तत् सम्यक् प्रतीतिः, सम्यक् ज्ञानं नास्ति, यथार्थ ज्ञानं नास्ति। यतो हि यथा अर्थः भवति तथैव ज्ञानं सम्यक् ज्ञानम् उच्यते। यत् प्रकारकः अर्थः तत् प्रकारकं ज्ञानं। घटे घटत्वं भवति, अतः घटे घटत्व प्रकारकं ज्ञानं। समान प्रकारकत्वं विषय ज्ञानयोः यत्र भवति तत्रैव यथार्थ ज्ञानं स्वीक्रियते। रज्जौ सर्पत्वं नास्ति, किन्तु ज्ञाने सर्पत्वं प्रकारतया भाषते, अतः इदं भ्रमात्मकं ज्ञानं वर्तते। सहृदयानाम् अयं नटः रामः इति ज्ञानं सम्यक् प्रतीतिः नास्ति, यथार्थ ज्ञानं नास्ति। एवं संशयात्मिका अपि प्रतीतिः नास्ति। यतो हि अयं नटः रामः अस्ति अथवा अयं नटः रामः नास्ति, रामः स्याद् वा रामः न स्याद् वा, एतादृशं संशयात्मकं ज्ञानं, संशयात्मिका प्रतीतिः अपि स्वीकर्तुं न शक्यते। यतः एषा प्रतीतिः तत्र सहृदये न भवति, अनुमानमेव न स्यात्।
सादृश्य प्रतीतिः अपि नास्ति अयं नटः रामसदृशः वर्तते इति रामस्य सादृश्यम् अपि तत्र ज्ञातुं न शक्यते। यतो हि रामसदृशोऽयम् एतादृशी प्रतीतिः न भवति। किंच रामः न केनापि साक्षात्कृतः, अतः तत्सादृश्यं रामगतधर्मस्य अत्र दर्शनं नटे कर्तुं न शक्यते। अथवा शब्दात् प्रतीतः यः रामः वर्तते तस्य सादृश्यं यदि उच्यते शब्देन शास्त्रेण प्रतीतं यत् रामे धनुर्धारणं भवति तद्धनुर्धारित्वादयः धर्माः ये सन्ति तस्मात् कारणात् रामसदृशोऽयं कि अयमपि नटः धनुर्धारयति अथवा दुष्यन्तसादृश्यं मन्यते। किन्तु एतादृशी प्रतीतिः अनुभव सिद्धा नास्ति कि रामसदृशोऽयम् इति सहृदयाः न विदन्ति। इत्थं सम्यक् प्रतीतिः अपि नास्ति, मिथ्या सादृश्य प्रतीतिः अपि नास्ति, एवं च संशयात्मिका प्रतीतिः नास्ति। तर्हि भ्रमात्मिका प्रतीतिः भवतु। सहृदयानाम् अत्र भ्रमः भवति। दुष्यन्तत्वाभाववति नटे दुष्यन्तत्वस्य या प्रतीतिः वर्तते अतस्मिन् तद्बुद्धिः या वर्तते सा भ्रमात्मिकायस्तु। यस्याः बुद्धेः उत्तरकाले बाधः भवति सा एव बुद्धिः भ्रमः उच्यते। तर्हि भ्रमात्मिका अपि एषा प्रतीतिः तत्र न स्वीकर्तुं शक्यते। यतः सहृदयाः जानन्ति यत् अयं भ्रमः नास्ति। सहृदयाः नटं नटत्वेन जानन्तः अपि तं नटं दुष्यन्तं मन्वते। एतादृशं यत् ज्ञानम् अस्ति अयं नटः दुष्यन्तः इति ज्ञानं यत् वर्तते तज्ज्ञानम् एतेभ्यः सम्यक् ज्ञानादिभ्यः विलक्षणं ज्ञानं वर्तते। तज्ज्ञानम् उच्यते चित्रतुर्गादि न्यायेन। यथा घटस्य यथा अश्वस्य चित्रं दृश्यते तर्हि चित्रम् एव दृष्ट्वा उच्यते अयम् अश्वः। तो यः ज्ञाता भवति स जानाति, जानन्नपि तं तत् चित्रम् अश्वं मन्यते। तथैव सहृदयाः अत्र नटत्वेन नटं जानन्तः अपि दुष्यन्तत्वेन जानन्ति। अतः अयं भ्रमः वक्तुं न शक्यते। भ्रमस्थले हि रज्जुः सर्पत्वेन न प्रतीयते, किन्तु सहृदयानाम् अत्र नटः नटत्वेनापि प्रतीयते, सहृदयैः नटत्वेनापि प्रतीयते। अतः भ्रमात्मकं ज्ञानं नास्ति। तो चित्रतुर्गादि न्यायेन जायमानं विलक्षणम् एव इदं ज्ञानं वर्तते। तज्ज्ञानं यत् वक्तुं शक्यते आहार्यात्मकं ज्ञानं भवति। आहार्य ज्ञानम् उच्यते बाधकालिकेच्छाजन्यं ज्ञानम् आहार्यं भवति। बाधकालेव स्वेच्छया जन्यं मम इच्छा वर्तते यत् अस्ति चित्रम् अहं तत् चित्रम् अश्वरूपेण जानीयाम्। एवं वर्तते नटः, किन्तु तं सहृदयाः स्वेच्छया दुष्यन्तं स्वीकुर्वन्ति। अतः चित्रतुर्गादि न्यायेन यज्ञानं वर्तते व्यवहारे दृश्यते। कस्यचित् गृहे कश्चित् गच्छति तत्र तुर्गस्य चित्रं भवति। तर्हि कश्चित् पृच्छति इदं किम् अस्ति, तर्हि उच्यते अयं तुर्गः वर्तते। तो चित्रतुर्गादि न्यायेन नटः यः वर्तते स दुष्यन्तत्वेन गृहीतः भवति, ज्ञातः भवति। अत्र पंडितराजेन सम्यक् प्रतीत्यादीनाम् उल्लेखः न कृतः, किन्तु गृहीते इति पदस्य व्याख्याने ताः प्रतीतयः अपि याः काव्यप्रकाशे उक्ताः ताः अपि ज्ञातव्याः भवन्ति।
तो चित्रतुर्गादि न्यायेन नटस्य दुष्यन्तत्वेन ज्ञानं भवति, आहार्यात्मकं ज्ञानं भवति। जानन्नपि कश्चित् अयं पुरुषः वर्तते किन्तु उच्यते निश्चयं कृत्वापि उच्यते अयं पुरुषः विशालः यदि भवति तर्हि अयं पर्वतः वर्तते। मुखं जानन्नपि कश्चित् वदति चन्द्रः वर्तते। तथैव अत्र आहार्यात्मकम् एव ज्ञानं स्वीकरणीयम्। नटे दुष्यन्ताभेदः प्रतीयते, आहार्यात्मकं ज्ञानं तत्र भवति। अतः रूपकच्छाया यत्र भवति मुखं चन्द्रः इतिवत्, अतएव नाटकं रूपकनाम्नापि उच्यते इत्यपि केषाञ्चित् मतं टीकाकाराणां काव्यप्रकाशव्याख्यायां विवरणकारैः एवं प्रतिपादितं वर्तते। अस्तु, दुष्यन्तादिगतः रत्यादिः यदा अनुमीयमानः भवति तदा रसः उच्यते। रत्यादिः कुत्र अनुमीयते? तर्हि नटे पक्षे, नटरूपे पक्षे अनुमीयते। कुत्र, कीदृशे पक्षे? तो गृहीते ज्ञाते। केन रूपेण ज्ञाते? तो दुष्यन्तत्वेन गृहीते। तो गृहीते ज्ञान विषयीकृते। कस्य ज्ञानस्य विषयीकृते? तो चित्ततुर्गादि न्यायेन ज्ञायमानं यद् भवति ज्ञानं तेन गृहीते ज्ञाते। तो दुष्यन्तत्वेन गृहीते नटे पक्षे अनुमीयमानः दुष्यन्तादिगतः रत्यादिः रसः उच्यते। पुनः लिंगं साधनं प्रदर्श्यते। धूमेन बह्नेः अनुमानं भवति। अत्र रत्यादेः अनुमाने साधनानि कानि सन्ति तर्हि उच्यते विभावादिभिः। विभावादयः ये भवन्ति, नायिकादयः एवं रोमाञ्चादयः, लज्जादयः, तो विभावादिभिः एते विभावादयः वास्तवाः न भवन्ति। नटः हि तत्र अनुभावं व्यभिचारिणं च स्वगतं व्यभिचारी भावं च अभिनयेन प्रदर्शयति। अतः ते एवं सीता अपि या शकुन्तला अपि तत्र वर्तते, सा शकुन्तला अपि कृत्रिमा अस्ति, यतो हि नटी अस्ति। तो एते विभावादयः यद्यपि कृत्रिमाः सन्ति, कृतकाः सन्ति, वास्तवाः न सन्ति, किन्तु सहृदयाः तान् विभावादीन् अकृत्रिमान् एव मन्यन्ते। त विभावादिभिः अनुमीयमानः कीदृशैः विभावैः? तो कृत्रिमैः अपि कृतकैः अपि अकृत्रिमतया गृहीतैः। अकृत्रिमत्वेन वास्तवत्वेन गृहीताः ये भवन्ति, ज्ञाताः भवन्ति, ये विभावादयः तैः अनुमीयमानः यः वर्तते रत्यादिः स वर्तते रसः। एवं अनुमिति विषयः रत्यादिः रसः। अनुमित्यात्मकं ज्ञानं तु सहृदये भवति, किन्तु अनुमितेः विषयः यः वर्तते दुष्यन्तादि विषयकः रत्यादिः स नटगतत्वेन अनुमीयते, नटे स्वीक्रियते सहृदयैः। तत्र नटे येषां सत्ता भाति। अत्र पुनः प्रश्नः भवति, अनुमितिः कथं? तत्र दुष्यन्तत्वेन गृहीतः यः वर्तते नटः, तस्य नटस्य ज्ञानं प्रत्यक्षात्मकं भवति। यतो हि तेन नटेन सह सामाजिकानां चक्षुषः सन्निकर्षः भवति। अतः चक्षुः सन्निकर्षजन्यं ज्ञानं प्रत्यक्षं वर्तते। एवं नटादिगत चेष्टादीनां ज्ञानम् अपि संयुक्त समवाय सन्निकर्षेण प्रत्यक्षं वर्तते। चक्षुषा संयुक्तः भवति दुष्यन्तत्वेन गृहीतः नटः,
तस्मिन् संयुक्ते नटे समवाय संबंधेन चेष्टादयः तिष्ठन्ति। अतः एवं तत्र चेष्टादीनां नटस्य च प्रत्यक्षात्मकं ज्ञानं भवति। अनेन ज्ञानेन विभावादीनां ज्ञानेन प्रत्यक्षात्मकेन ज्ञानेन नटे रत्यादेः अनुमितिः भवति। अत्र रत्यादयः एव अनुमेयाः भवन्ति। विभावादयः ये सन्ति ते तु प्रत्यक्ष विषयाः सन्ति। तो एतादृशे स्थले वेदान्तिभिः तत्र ज्ञानद्वयं स्वीक्रियते। यथा पर्वतः अस्ति स प्रत्यक्षात्मक ज्ञानस्य विषयः भवति। एवं अनुमिति विषयत्वं तत्र केवले बहनौ एव स्वीक्रियते। तथैव अत्र अनुमिति विषयत्वं रत्यादौ भवति। एवं प्रत्यक्ष विषयत्वं तत्र विभावादौ भवति। तर्हि अत्र किं मन्तव्यम्? अत्र अनुमित्यात्मकम् एव ज्ञानम् अनुमितिः एव ज्ञानरूपेण स्वीकरणीया अथवा प्रत्यक्षं ज्ञानम् अत्र स्वीकरणीयम् इति प्रश्नः उदेति। तस्य प्रश्नस्य उत्तरं दातुम् अग्रे उच्यते भिन्ने विषये अनुमिति सामग्र्याः बलवत्वात्। अस्याः पंक्तेः अर्थः वर्तते नैयायिकैः स्वीक्रियते यत् यत्र अनुमितेः अपि सामग्री भवति अर्थात् अनुमितेः अपि कारणं व्याप्ति ज्ञानादि भवति। एवं च प्रत्यक्षात्मक ज्ञानस्यापि सामग्री चक्षुसन्निकर्षादि भवति। तत्र यदा अनुमिति सामग्र्याः विषयः भिन्नः भवति एवं प्रत्यक्ष सामग्र्याः विषयः अन्यः भवति तदा विषय भेदे भिन्ने विषये अनुमिति सामग्री एव बलवती स्वीक्रियते। अनुमिति सामग्री या वर्तते व्याप्ति ज्ञानादि तस्य एव व्याप्ति ज्ञानादेः बलवत्ता नैयायिकैः स्वीक्रियते। अत्र एवं योजयितुं शक्यते यत् अत्र चक्षुः सन्निकर्षः प्रत्यक्षस्य सामग्री वर्तते। चक्षुसन्निकर्षादि अत्र चाक्षुष प्रत्यक्षस्य सामग्री अस्ति। तस्याः चाक्षुष सामग्र्याः विषयः यत्र वर्तते नटः नटगतः चेष्टादि तत्र वर्तते। नटे चेष्टादि दर्शन रूप व्याप्ति ज्ञानं यत् वर्तते तत् व्याप्ति ज्ञानेन अत्र घटिता अस्ति अनुमिति सामग्री अर्थात् चेष्टादि ज्ञानम् अस्ति अनुमिति सामग्री। एवं च चक्षुसन्निकर्षादि वर्तते प्रत्यक्ष सामग्री। तो शकुंतला दौ या रतिः वर्तते शकुंतलादि विषयिका जा रतिः नटे वर्तते तया रत्या संबद्धानां चेष्टादीनां दर्शनं यत् वर्तते तद्दर्शनं तत्प्रत्यक्षम् अनुमितेः सामग्री अस्ति। किंतु चक्षुसन्निकर्षादि प्रत्यक्षस्य सामग्री वर्तते। तत्र भिन्ने विषये प्रत्यक्ष सामग्र्याः अपेक्षया अनुमिति सामग्र्याः बलवत्ता स्वीक्रियते। अतः एतादृशे स्थले अनुमित्यात्मकम् एव ज्ञानं स्वीक्रियते। अनुमिति सामग्र्या प्रत्यक्ष सामग्र्याः बाधः अत्र भवति। किंतु यत्र
अनुमिति सामग्र्याः विषयः एवं च प्रत्यक्ष सामग्र्याः विषयः एक एव भवति, भिन्नः न भवति। स्थाणुः पुरुषो वा इत्यत्र यदा प्रत्यक्षस्य संशयः भवति तो संशय रूपं यदत्र प्रत्यक्षं वर्तते तत्र प्रत्यक्ष सामग्री या वर्तते पुरुषत्वस्य ज्ञापिका। यदि पुरुषः स तत्र अस्ति तर्हि पुरुषत्वस्य ज्ञापिका या अस्ति प्रत्यक्ष सामग्री संयुक्त समवाय रूपा सा बलवती भवति। एवं च अनुमिति सामग्री या तत्र भवति पुरुषत्वस्य अनुमापिका या सामग्री भवति। तो पुरुषत्वस्य अनुमापिका या सामग्री यानि साधनानि भवन्ति तानि साधनानि तत्र प्रत्यक्ष सामग्र्या बाधन्ते। अत्र पृथग् रूपेण एकं विशिष्टं अपरं व्याख्यानम् अपेक्षितं भवति। अत्र प्रकृते एतदेव ज्ञातव्यं भवति यत् भिन्ने विषये प्रत्यक्षस्य सामग्र्याः विषयः यदि भिन्नः भवति, अनुमितेः सामग्र्याश्च विषयः भिन्नः भवति, तत्र तु अनुमिति सामग्री बलवती भवति। अतः तत्र अनुमितिः एव स्वीक्रियते। अतो अनुमित्यात्मकम् एकमेव ज्ञानं तत्र स्वीक्रियते, न तु दार्शनिकान्तरवत् प्रत्यक्षात्मकम् अंशतः प्रत्यक्षात्मकम् अंशतश्च अनुमित्यात्मकं ज्ञानं न स्वीक्रियते। पर्वते वह्नि रूपम अंशम आदाय अनुमिति रूपम ज्ञानम, पर्वत रूपम अंशम आदाय प्रत्यक्षात्मकं ज्ञानं यथा स्वीक्रियते तथा अत्र न्यायमते न स्वीक्रियते। यत्र हि प्रत्यक्ष सामग्री चक्षु सन्निकर्षादि भिन्ना वर्तते, तस्याः विषयः भिन्नः वर्तते। एवं च अनुमिति सामग्र्याः विषयः तत्र भिन्नः भवति। अतः एतादृशे स्थले नैयायिकैः अनुमिति सामग्र्याः बलवत्वं स्वीक्रियते। तदेव अत्र उच्यते कि भिन्ने विषये अनुमिति सामग्र्याः बलवत्वात् बलीयत्वात् अनुमीयमानः रसः इति अपरे श्री शंकुक प्रभृतयः वदन्ति। एवं अस्य मतस्य निष्कर्षः एवं वक्तुं शक्यते यत् सहृदयाः नटं दुष्यन्तं मन्यन्ते। अयं दुष्यन्तः इति ज्ञानं न यथार्थ ज्ञानं वर्तते, नापि संशयात्मकं ज्ञानम् अस्ति, नापि सादृश्य ज्ञानम् अस्ति, नापि भ्रमात्मकं ज्ञानम् अस्ति। भ्रमात्मक ज्ञाने ही तत्र वर्तमानः यः अन्यः धर्मः भवति स न साक्षात्क्रियते। यथा रज्जु सर्पे रज्जुत्वं न साक्षात्क्रियते, किंतु अत्र नटे नटत्वम् अपि साक्षात्क्रियते, एवं दुष्यन्तत्वम् अपि साक्षात्क्रियते। अतः अयं दुष्यन्तः इति ज्ञानं चित्रतुर्गादि न्यायेन आहार्य रूपं स्वीकर्तुं शक्यते। इत्थम् आहार्य ज्ञानस्य विषयः आहार्य रूपेण ज्ञानेन गृहीतः यः नटः भवति तस्मिन्नेव नटे दुष्यन्तादि निष्ठः दुष्यन्तादो वर्तमानः रत्यादि भावः अनुमीयते। तत्र अनुमाने साधनानि भवन्ति विभावादयः। एते विभावादयः अपि यद्यपि भवन्ति कृत्रिमाः कल्पिताः भवन्ति, तथापि ते विभावादयः सहृदयेषु या सहृदयता भवति तद्वशात् अकृत्रिमत्वेनैव तेऽपि गृह्यन्ते। अर्थात् विभावादिषु कृत्रिमत्वम् अस्ति,
किंतु ते सहृदयतावशात् अकृत्रिमान् एव विभावादीन् स्वीकुर्वन्ति एतैः विभावैः विभावादिभिः रत्यादिः नटरूपे पक्षे अनुमीयते। रत्यादीनाम् इदं यत् अनुमानं वर्तते तत् पर्वतादौ बह्न्यादीनाम् अनुमानात् भिन्नं वर्तते, विलक्षणं वर्तते, चमत्कारी वर्तते। लौकिकाः बह्न्यादयः पदार्थाः ये सन्ति तेषां ज्ञानेन, तेषां पर्वतादौ अनुमित्यात्मज्ञानेन तथा आनन्दः न भवति। यदि एकदा अनुमानं जायते पर्वतादौ बहनेः तर्हि पुनः पुनः तत्र बहनेः अनुमानं न भवति। किन्तु रत्यादयः ये सन्ति रसनीयाः पदार्थाः भवन्ति, रमणीयाः पदार्थाः भवन्ति, अतः ते पुनः पुनः अनुमीयन्ते। अतः रमणीयत्वं वर्तते रत्यादिषु। अतः रत्यादीनाम् अनुमानं यद् भवति तेन अनुमानेन रत्यादीनाम् अनुमित्या सहृदयेषु आनन्दः भवति, आनन्दविशेषः भवति। अतएव काव्यप्रकाशे उक्तं वस्तु सौन्दर्यबलात् अन्यानुमानविलक्षणः अयं रत्यादिः भवति। रत्यादीः तर्हि वस्तु सौन्दर्यबलात् वस्तु यद् भवति, यः अर्थः भवति, तर्हि अर्थे एव काचन रमणीयता भवति। तो अर्थगतः एव कश्चन विशेषः भवति, अतिशयः, यस्य अर्थस्य ज्ञानेन आह्लादः भवति, आनन्दः भवति। अर्थगतः एव कश्चन विशेषः भवति, अतिशयः, यस्य ज्ञानेन कदाचित् तथा आनन्दः न भवति। तो अन्ये जे अनुमीयमानाः सन्ति पर्वतादौ बह्न्यादयः तत्र रसनीयता नास्ति, पुनः पुनः भावनीयता नास्ति, आस्वाद्यता नास्ति। किन्तु रत्यादौ आस्वाद्यता वर्तते, यतो हि रत्यादयः पदार्थाः स्वतः रमणीयाः सन्ति। अतः अन्यानुमानेन विलक्षणः वर्तते इत्यपि काव्यप्रकाशे उक्तं, तदपि अत्र योजनीयं भवति। सहैव अत्र इदमपि किमपि दार्शनिकमतं ध्वनितं यत् प्रत्यक्षस्य चक्षुसन्निकर्षादि रूपं यत् कारणं भवति, एवं च अनुमितेः कारणं व्याप्तिज्ञानादि च भवति। तत्र द्वयोः कारणयोः प्रत्यक्षानुमानकारणयोः विषयः यदा एक एव भवति तदा अनुमान सामग्री या भवति, अनुमानस्य कारणं यद् भवति तत् प्रत्यक्ष कारणेन बाधितं भवति, तत्र प्रत्यक्षम् एव स्वीक्रियते। स्थाणु वा पुरुषो वा इत्यत्र पुरुषत्वस्य प्रत्यक्षस्य सामग्री वर्तते संयुक्त समवाय रूपा, एवं पुरुषत्वस्य साधिका पुरुषत्व व्याप्याः तादृक् चेष्टादयः अपि तत्र भवन्ति। किन्तु तत्र विषयः साध्यः यः वर्तते स पुरुषत्वम् एव वर्तते। तो प्रत्यक्षस्यापि तत्र पुरुषत्वम् एव साध्यं वर्तते, एवं अनुमित्यापि पुरुषत्वम् एव साधनीयम्। अतः तत्र अनुमान सामग्र्या प्रत्यक्ष सामग्री बाध्यते। किन्तु पर्वतो बह्निमान् धूमात् इत्यत्र द्वयोः सामग्र्योः विषयः भिन्नः अस्ति। अतः चेष्टादि ज्ञानं यद् भवति तस्य विषयः चेष्टादि भवति, नटः भवति। किन्तु व्याप्ति ज्ञानस्य शकुन्तलादि रतेः व्याप्तिः या चेष्टादिषु वर्तते, तद् व्याप्ति ज्ञानस्य विषयश्चेष्टादयः भवन्ति। एवं च
विषय भेदात् अत्र अनुमिति सामग्री एव बलवती अस्ति, अतः अनुमिति ही एव स्वीकरणीया, न तो प्रत्यक्षात्मकं ज्ञानम चेष्टाद्यंसे नटाद्यंसे प्रत्यक्षात्मकं ज्ञानम रत्याद्यंसे च अनुमित्यात्मकं ज्ञानम इति ज्ञानद्वयं न स्वीकरणीयम्, अत्र रसादीनाम अनुमिति ही एव स्वीकरणीया। इत्थं नटरूपे पक्षे अनुमीयमानः शकुन्तलादि विषयकः यः रत्यादिः स एव रसपदार्थतया उच्यते इति तात्पर्यम्।